பூமாதேவி அன்பர்கள் அனைவருக்கும் வணக்கம் இன்று தேய்பிரை பஞ்சமியில் உடனடி பலன் தரும் வாராகி அனுகிரக அட்டகத்தினை பாராயணம் செய்வோம் ஈஸ்வர மாதர் ஜகத் ரசன நாடக சூத்திரதாரக சத்வத் ரூபமா கலயித்தும் பரமாத்தோயம் व्यमीश्वरपदं समुपैदि दादृक को अन्यक्तवं किमिव दावगमाददाधु नामाणि किन्दुघनस्तवलोकतुण्डे नाडम्बरं सप्रसति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधीर्यतो यद् ध्वन्नामसंस्तिर्यं ननु न स्ति त्वच्चिन्तनादरसमुल्लसदप्रमेयान् दो दद्यात्समुदितस्फुररोमहर्षः मातर्नमामि सुधिराणि सदेत्यमुत्वा। अव्ययेतमिति पुरदत्तयालो इन्द्रेन्दुमौलिविदिकेशवमौलिरत्न रोचिस्तयोज्ज्वलितपादसरोजयुग्मे चेतौ न तौ मम सदा प्रतिबिम्बिता त्वं भूयाभवाणि सदोरुहारे लीलोद्रदाक्षितलस्य वराहमूर्तेहमूर्तिरकिलार्तकरी त्वमेव प्रालेह रश्मिशुक सा त्वं देवि वामदनुबाकराकरस्य मम्बतप्तकनकोज्ज्वलकान्तिमन्तः ये चिन्तयन्ति युवदीदनुमागलान्तां चक्रायुधां त्रिनयनाम्बरपोतृवक्त्रां तेषां पदाम्बुजयुखं प्रणमन्ति देवाः त्वत्सेवनस्कलित पापश यस्य मातः मोक्षोऽपि यस्य न सतो गणनामुपैति देवासुरोरकन्द्रुपालनमस्य पादः तत्र श्रियक्पडुगिर कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायाम् किं दुर्लभं त्वयि विधानुवदर्क्षितायां किं दुर्बरं त्वयि सकृत् सम्प्रतिमागदायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम् किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानुवदर्क्षितायाम् किं दुर्बरं त्वयि सकृत् सम्प्रतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम् इति श्रीवाराग्यनुष्ठाग्रहं सम्पूर्णम्